एवं पठनम् इयञ्च पठना रीतिः श्री विष्णु विश्वादि मूल माया लोल देव सर्वेश परमं वनिन्दुजनम् आवुदनु काणु दड मल्टीं नंबिहुदो आविचित्र के नमिसो मंकुतिम्म इत्येवं बहुभिः विधानैः पठितुमलं छन्दो घोषः तत्र व्यक्तं यथा अनुभूयेत तथा हि नाम पठितव्यं तावदेव चतुर्मात्राणां गणानां आवर्तनं श्रूयेत श्री विष्णु विश्वादिमूल मायालोल देव सर्वेश परबुम्मनिन्दुजनम् आवुदनु काणुदोडम् अल्तीं नम्बिहुदो आ विचित्रके नमिसो मंकुतिम्म इत्येवं पदानुसारि पठनम् पूर्वञ्च मया छन्दोगत्यनुसारेण पठितं तत्र भवद्भिः सेड्यापुकृष्णभट्टवर्यैः पद्यगतिः द्वेधा खलु विभक्ता तत्र छन्दः पदगतिः भाषापदगतिः इति अनयोः द्वयोरपि गत्योः सम्मेलनेन पद्यगतिः साक्षात् आञ्जस्येन उन्मिषति इति तत् इदम् अवभासते श्रीविष्णुविश्वादिमूल मायालोल देव सर्वेश परबोम्मनिन्दुजनम् आवुदनु काणदोडमल्तीं नम्बिहुदो आ विचित्रके नमिसो मंकुतिम्मा इत्येवं धन्यवादः।